राम राम राम। गुरुरेव गतिः गुरुमेव भजे गुरुणैव सहास्मि नमो गुरवे। न गुरोः परमं शिशुरस्मि गुरोर्मतिरस्ति गुरौ मम पाहि गुरो। श्रीशैलेशदयापात्रं धीभक्त्यादिगुणार्णवं यतीन्द्रप्रवणं वन्दे रम्यजामातरं मुनिं। लक्ष्मीनाथसमारम्भां नाथयामुनमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। वक्रतुण्डमहाकाय कोटिसूर्यसमप्रभ अविघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। हयग्रीव हयग्रीव हयग्रीवेति यो वदेत् तस्य निस्सरते वाणी जह्नुकन्या प्रवाहवत्। विना वेङ्कटेशं ननाथो ननाथः सदा वेङ्कटेशं स्मरामि स्मरामि। हरे वेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ। असाध्य साधक स्वामिन् असाध्यं तव किं वद रामदूत दया सिन्धो मत्कार्यं साधय प्रभो। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। Ram Ram Ram. Welcome to all of you for the 17th class of learning to chant Vishnu Sahasranama Stotram. My sincere salutations to all the learned scholars who are elderly scholars who are in this journey with us, and my thank you for all of you for making time and joining this class today. Dhanyavadaha. This used to be the last slide. There were many questions with this. Where can we find the course material? Here is the course material link for the course material, sanskritfromhome.in. I'm putting it on as first so that for people who have joined recently can make use of this. The YouTube channel, please subscribe for the YouTube channel, which is Samskrita Pathshala, Vyoma hyphen Samskrita Pathshala. You can subscribe. You can get all the recordings of the classes. There are so many other courses and products of Vyoma which you can see, have a look at in from the digitalsanskritguru.com. If you have any questions about the class, any doubts, please email to yatirajan.vyoma@gmail.com. I will be able to answer that. With that, we will start with the dhyana shlokas. Issue. ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। व्यासं वसिष्ठनप्तारं अथ ध्यानम् क्षीरोदन्वत्प्रदेशे शुचिमणिविलसत्सैकते भौक्तिकानां मालाक्लृप्तासनस्थस्फटिकमणिनिभैर्मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरदभ्रैरुपरि विरचितैर्मुक्तपीयूषवर्षैः आनन्दीनः पुनीयादरिनलिनगदा शङ्खपाणिर्मुकुन्दः। भूः पादौ यस्य नाभिर्विरदसुलनिलश्चन्द्रसूर्यौ च नेत्रे कर्णावाशा शिरोद्यौर्मुखमपि दहनो यस्य वास्तेयमब्धिः अन्तस्थं यस्य विश्वं सुरनरखदगो भोगिगन्धर्वदैत्यैः चित्रं रम्यते तं त्रिभुवनवपुषं विष्णुमीशं नमामि। ॐ नमो भगवते वासुदेवाय। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं
लक्ष्मीकान्तं कमलनयनं योगिहृध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्कं कौस्तुभोद्भासिताङ्गं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथम् नमः समस्तभूतानामादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम् छायायां पारिजातस्य हेमसिंहासनोपरि आसीनमम्बुदश्याममायताक्षमलङ्कृतं चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षसं रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये। ॐ विष्णु विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा एकनिमिषं तत्र वषट्कारः विश्वं विष्णुर्वषट्कारः विश्वं विष्णुर्वषट्कारः वषट्कारः भूतभव्यभवत्प्रभुः भूतकृद्भूतकृद्भावः भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदान्नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः सर्वशिवस्थाणुः भूतादिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभूः शम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो हृषीकेशः पद्मनाभोऽमरप्रभुः विश्वकर्मा मनुस्त्वष्टा स्थविष्टस्थविरोद्धुवः अग्राह्यः शाश्वतः कृष्णः लोहिताक्षः प्रदर्दनः प्रभूतस्त्रितकुब्धाम पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणः ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भः माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान् सुरेशः शरणं शर्म विश्वरेताः प्रजाभवः अः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः। धन्यवादः। अजः सर्वेश्वरः सिद्धः सिद्धि सर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः वसुर्वसुमना सत्यः समात्मा सम्मितः समः अमोघः पुण्डरीकाक्षः वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुः विश्वयोनिषुचिश्रवाः अमृतः शाश्वतस्थाणुः वरारोहो महातपाः सर्वगः सर्वविद्भानुः विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गः वेदाङ्गो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षः धर्माध्यक्ष कृताकृतः चतुरात्मा चतुर्व्यूहः चतुर्दंष्ट्रश्चतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनि पुनर्वसुः उपेन्द्रो वामनः प्रांशुः अमोघः शुचिरूर्जितः अतीन्द्रः सङ्ग्रहः सर्गः
धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायः महोत्साहो महाबलः महाबुद्धिर्महावीर्यः महाशक्तिर्महाद्युतिः अनिर्देश्यवपुः श्रीमान् अमेयात्मा महाधृधृत् महेश्वासो महीभर्ता श्रीनिवासः सताङ्गतिः अनिरुद्धः सुरानन्दः गोविन्दो गोविदाम्पतिः मरीचिर्दमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धिमान् स्थिरः अजो दुर्मर्षणः शास्ता विश्रुतात्मा सुरारिहा गुरुर्गुरुतमो धाम सत्यः सत्यपराक्रमः निमिषो निमिषस्रग्वी वाचस्पतिरुदारधीः अग्रणीर्ग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः सम्प्रमर्दनः अहः संवर्तको वह्निः अनिलो धरणीधरः Urmi tatra avartano can you chant once again? आवर्तनो निवृत्तात्मा संवृतः सम्प्रमर्दनः तत् संवृतः संप्रमर्दनः आवर्तनो निवृत्तात्मा संवृतः सम्प्रमर्दनः अहः संवर्तको वह्निः अनिलो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वधृक् विश्वभुग्विभुः सत्कर्ता सत्कृतः साधुः जह्नुर्नारायणो नरः असङ्ख्येयो प्रमेयात्मा विशिष्टः शिष्टकृच्छुचिः सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदः सिद्धिसाधनः वृषाही वृषभो विष्णुः वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः शिपिविष्टः प्रकाशनः ओजस्तेजोद्युतिधरः प्रकाशात्मा प्रतापनः ऋद्धस्पष्टाक्षरो मन्त्रः चन्द्रांशुर्भास्करद्युतिः अमृतांशोद्भवो भानुः शशबिन्दुः सुरेश्वरः औषधं जगतः सेतुः सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः युगादिकृत्युगावत्तः नैकमाजो महाशनः अदृश्योऽव्यक्तरूपश्च सहस्रजितनन्तजित् इष्टो विशिष्टः शिष्टेष्टः शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रथितः प्राणः प्राणदो वासवानुजः अपान्निधिरधिष्ठानम् अप्रमत्तः प्रतिष्ठितः स्कन्दः स्कन्दधरो धुर्यः वरदो वायुवाहनः वासुदेवो बृहद्भानुः आदिदेवः पुरन्दरः अशोकस्तारणस्तारः शूरः शौरिर्जनेश्वरः अनुकूलः शतावत्तः पद्मी पद्मनिभेक्षणः पद्मनाभोरविन्दाक्षः पद्मगर्भः शरीरभृत् महर्धिर्ऋद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलः शरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यः
लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितो मार्गः हेतुर्दामोदरः सहः महीधरो महाभागः वेगवानमिताशनः उद्भवः क्षोभणो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायोऽप्यवस्थानः संस्थानस्थानदो ध्रुवः परद्धिः परमस्पष्टः तुष्टः पुष्टः शुभे क्षणः। धन्यवादः। Urmi, we will learn from the 43rd shloka today. Ramo viramo viratah रामो विरतः रामो विरामो विरतः मार्गो नेयो नयो नयः मार्गो नेयो नयः मार्गो नेयो नयः वीरशक्तिमतां श्रेष्ठः वीरशक्तिमतां श्रेष्ठः वीरशक्तिमतां श्रेष्ठः धर्मो धर्मविदुत्तमः धर्मो धर्मविदुत्तमः धर्मो धर्मविदुत्तमः। Very good, thank you. The letters to note in the shloka. One clarification: in many of the text, it is also Ramo, Viramo, Virajo. Virajaha is also there. That is Pathabheda. Virataha is also there. We saw in some of the books, and as we have learnt from our guru and from our seniors, it is we are teaching is as Virataha. So in some text, if you see as Virajaha, that's also correct. What we have also done is we have updated in our text, we have updated that as Virataha. So we will in this class we will learn it as Ramo Viramo Virataha. Margo Neyo Neyo Neyaha Viraha Shaktimatam. Visarga is followed by Shakara. Viras Shaktimatam. Shreshtha is Mahaprana there. Dharmaha, Dha is Mahaprana. Again, Dharma Viduttamaha, Dha is Mahaprana. Please note this while chanting this shloka. Ramo Viramo Virataha Margo Neyo Nayo Nayaha. रामो विरामो विरतः मार्गो नेयो नयः रामो विरामो विरतः मार्गो नेयो नयः वीरशक्तिमतां श्रेष्ठः धर्मो धर्मविदुत्तमः वीरशक्तिमतां श्रेष्ठः धर्मो धर्मविदुत्तमः वीरशक्तिमतां श्रेष्ठः धर्मो धर्मविदुत्तमः रामो विरामो विरतः मार्गो नेयो नयो नयः वीरशक्तिमतां श्रेष्ठः धर्मो धर्मविदुत्तमः रामो विरामो विरतः मार्गो नेयो नयः वीरशक्तिमतां श्रेष्ठः धर्मो धर्मविदुत्तमः रामो विरामो विरतः मार्गो नेयो नयः वीरशक्तिमतां श्रेष्ठः धर्मो धर्मविदुत्तमः। अमोघ। वैकुण्ठः पुरुषः प्राणः वैकुण्ठः पुरुषः प्राणः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः प्राणदः प्रणवः पृथुः प्राणदः प्रणवः पृथुः हिरण्यगर्भः शत्रुघ्नः हिरण्यगर्भः शत्रुघ्नः हिरण्यगर्भः शत्रुघ्नः
शत्रुघ्नः व्याप्तो वायुरधोक्षजः व्याप्तो वायुरधोक्षजः व्याप्तो वायुरधोक्षजः Many letters to highlight in this shloka. Vaikuntha, Thaka, Tha is Mahaprana there. Then Visarga is followed by Pakara. Therefore, it is Vaikuntha Purushaha. Shakara. Again, Shakara, Visarga is followed by Pa. Vaikuntha Purusha Pranaha. So, note all the letters clearly while chanting this. Vaikuntha Purusha Pranaha. Again, Shakara comes there. Vaikuntha Purusha Pranaha. Again, Pranadaha, Visarga followed by Pa, Pranadah Pranavah. Again, Visarga followed by Pa, Pranavah Pruthuhu. Tha is Mahaprana there. Pranadah Pranavah Pruthuhu. So note all this. Hiranyagarbha, Bha is Mahaprana. Then again, Visarga is followed by Shakara. Hiranyagarbha Shatrughnaha. Again, Gha is Mahaprana. Hiranyagarbha Shatrughnaha. Vyapto Vayura Dhokshajah. Dha is again Mahaprana. Please note all these letters while chanting this specific shloka. Vaikuntha Purusha Pranaha Pranadah Pranavah Pruthuhu. वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः हिरण्यगर्भः शत्रुघ्नः व्याप्तो वायुरधोक्षजः. हिरण्यगर्भः शत्रुघ्नः व्याप्तो वायुरधोक्षजः हिरण्यगर्भः शत्रुघ्नः व्याप्तो वायुरधोक्षजः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः हिरण्यगर्भः शत्रुघ्नः व्याप्तो वायुरधोक्षजः. वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः हिरण्यगर्भः शत्रुघ्नः व्याप्तो वायुरधोक्षजः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः हिरण्यगर्भः शत्रुघ्नः व्याप्तो वायुरधोक्षजः ऊर्मि ऋतुः सुदर्शनः कालः Urmi not there. Urmi, Sorry, sir. ऋतुः ऋतु सुदर्शनः कालः ऋतुः सुदर्शनः कालः ऋतुः सुदर्शनः कालः परमेष्ठी परिग्रहः परमेष्ठि परिग्रहः परमेष्ठि परिग्रहः. There is dirgha there. परमेष्ठी परिग्रहः परमेष्ठि परिग्रहः परमेष्ठि परिग्रहः. उग्रः संवत्सरो दक्षः उग्रः संवत्सरो दक्षः उग्रः संवत्सरो दक्षः. Good, you corrected in the second time. विश्रामो विश्वदक्षिणः विश्रामो विश्वदक्षिणः विश्रामो विश्वदक्षिणः. Let us to note here Rituhu Visarga followed by Sakara, hence it is Ritus Sudarshanah. Again Visarga followed by Kakara, Sudarshanah Kalaha. In Parameshthi, Tha is Mahaprana there. Parameshthi, Dirgha it is. Parameshthi, Parigraha, Ugraha, Samvatsaro, Ugra Samvatsaro. Again, Anuswara followed by Va, Samvatsaro, Ugra Samvatsaro Dakshaha. These are the letters to note in this shloka.
ऋतुः सुदर्शनः कालः परमेष्ठी परिग्रहः ऋतुः सुदर्शनः कालः परमेष्ठी परिग्रहः ऋतुः सुदर्शनः कालः परमेष्ठी परिग्रहः that parameshthi is not coming clear, Urmi. ऋतुः सुदर्शनः कालः परमेष्ठी परिग्रहः ऋतुः सुदर्शनः कालः परमेष्ठी परिग्रहः ऋतुः सुदर्शनः कालः परमेष्ठी परिग्रहः उग्रः संवत्सरो दक्षः विश्रामो विश्वदक्षिणः उग्रः संवत्सरो दक्षः विश्रामो विश्वदक्षिणः उग्रः संवत्सरो दक्षः विश्रामो विश्वदक्षिणः. Another thing to note is parameshthi is always ekara is always dirgha. Parameshthi, it is not parameshthi. In Sanskrita, ekara is always dirgha. It is always. It is like Venkatesha. Therefore, it is parameshthi. Just note that. Ritu sudarshanah kalah परमेष्ठी परिग्रहः उग्रः संवत्सरो दक्षः विश्रामो विश्वदक्षिणः. ऋतुः सुदर्शनः कालः परमेष्ठी परिग्रहः उग्रः संवत्सरो दक्षः विश्रामो विश्वदक्षिणः. ऋतुः सुदर्शनः कालः परमेष्ठी परिग्रहः उग्रः संवत्सरो दक्षः विश्रामो विश्वदक्षिणः. Urmi, I'm not sure if you are saying this correctly. I'm hearing as parigrihah. Parigrahah. Parameshthi parigrahah. परमेष्ठी परिग्रहः परमेष्ठी परिग्रहः. Now can you chant the full shloka once again? ऋतुः सुदर्शनः कालः परमेष्ठी परिग्रहः उग्रः संवत्सरो दक्षः विश्रामो विश्वदक्षिणः. Uttama. Amogha. विस्तारस्थावरस्थाणुः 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 प्रमाणं बीजमव्ययम् प्रमाणं बीजमव्ययम् प्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशः अर्थोऽनर्थो महाकोशः अर्थोऽनर्थो महाकोशः महाभोगो महाधनः महाभोगो महाधनः महाभोगो महाधनः. Tamam. Again, let us note in this shloka vistarah sthavarah. Visarga followed by sakara, therefore vistara sthavara. Again, additional sakara comes. Tha is mahaprana there. Sthavarah followed by sakara sthanuhu. Sthavara sthanuhu. Hence it is vistara sthavara sthanuhu. Note that. Pramanam bijamavayam. Artho tha is mahaprana. Artho nartho tha again is mahaprana. Mahabhogah bha is mahaprana. Mahadhanah. Please note all these letters while chanting this shloka. Vistarasthavarasthanuh pramanam bijamavyayam. विस्तारस्थावरस्थाणुः प्रमाणं बीजमव्ययम्
विस्तारस्थावरस्थाणुः प्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशः महाभोगो महाधनः अर्थोऽनर्थो महाकोशः महाभोगो महाधनः अर्थोऽनर्थो महाकोशः महाभोगो महाधनः विस्तारस्थावरस्थाणुः प्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशः महाभोगो महाधनः विस्तारस्थावरस्थाणुः प्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशः महाभोगो महाधनः विस्तारस्थावरस्थाणुः प्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशः महाभोगो महाधनः ऊर्मि अनिर्विण्णस्थविष्ठो भूः अनिर्विण्णस्थविष्ठो भूः अनिर्विण्णस्थविष्ठो भूः It is ani tata dada na not na. Anirvinnasthavishto bhuः अनिर्विण्णस्थविष्ठो भूः अनिर्विण्णस्थविष्ठो भूः धर्मयूपो महामखः धर्मयूपो महामखः धर्मयूपो महामखः नक्षत्रनेमिर्नक्षत्री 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 क्षमः क्षामः समीहनः क्षमः क्षामः समीहनः क्षमः क्षामः समीहनः So this is little like a tongue twister. Anirvinnah na and na, we should know the difference. Anirvinnah stha, again it is followed by sakara. Anirvinnah sthavishto, sa tha is mahaprana there. Anirvinnah sthavishto, again tha is mahaprana. Anirvinnah sthavishto bhuhu, bha is also mahaprana. Anirvinnah sthavishto bhuhu, dha is again mahaprana. Dharma yupo mahamakha, kha is mahaprana there. Note these. Again nakshatra nemir nakshatri. Kshamaha, we should say the visarga, then again kshamaha. Kshamaha, there is, we should split. Kshamaha, kshamas samihana, visarga followed by sakara. Kshamas samihanaha. That's how we will chant. Anirvinnastha vishto bhuhu dharmayupo mahamakha. अनिर्विण्णस्थविष्ठो भूः धर्मयूपो महामखः अनिर्विण्णस्थविष्ठो भूः धर्मयूपो महामखः नक्षत्रनेमिर्नक्षत्री क्षमः क्षामः समीहनः नक्षत्रनेमिर्नक्षत्री क्षमः क्षामः समीहनः नक्षत्रनेमिर्नक्षत्री क्षमः क्षामः समीहनः अनिर्विण्णस्थविष्ठो भूः धर्मयूपो महामखः नक्षत्रनेमिर्नक्षत्री क्षमः क्षामः समीहनः अनिर्विण्णस्थविष्ठो भूः धर्मयूपो महामखः नक्षत्रनेमिर्नक्षत्री क्षमः क्षामः समीहनः अनिर्विण्णस्थविष्ठो भूः
धर्मयूपो महामखः नक्षत्रनेमिर्नक्षत्री क्षमः क्षामः समीहनः मुख यज्ञ इज्यो महेज्यश्च यज्ञयुज्यो महेज्यश्च यज्ञयुज्यो महेज्यश्च क्रतुः सत्रं सतां गतिः क्रतुः सत्रं सतां गतिः क्रतुः सत्रं सतां गतिः सर्वदर्शी विमुक्तात्मा सर्वदर्शी विमुक्तात्मा सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सर्वज्ञो ज्ञानमुत्तमम् सर्वज्ञो ज्ञानमुत्तमम् comparatively easier shloka comparing to the other shlokas. Kratuhu satram satam gatihi satang gatihi. The nuswara followed by gakara, hence it is kaka gaganga satang gatihi. It becomes in the second line there is no speciality as such. The only thing is we should pronounce gnya correctly. Sarvagno jnanamuttamam. यज्ञ इज्यो महेज्यश्च क्रतुः सत्रं सतां गतिः यज्ञ इज्यो महेज्यश्च क्रतुः सत्रं सतां गतिः यज्ञ इज्यो महेज्यश्च क्रतुः सत्रं सतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् यज्ञ इज्यो महेज्यश्च क्रतुः सत्रं सतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् यज्ञ इज्यो महेज्यश्च क्रतुः सत्रं सतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् यज्ञ इज्यो महेज्यश्च क्रतुः सत्रं सतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् ऊर्मि सुव्रतः सुमुखः सूक्ष्मः सुव्रतः सुमुखः सूक्ष्मः सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत् सुघोष सुखदः सुहृत् सुघोष सुखदः सुहृत् मनोहरो जितक्रोधः मनोहरो जितक्रोधः मनोहरो जितक्रोधः वीरबाहुर्विदारणः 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 First line is little you have to note on too many things. Suvratah sumukha suvratah sumukha. Kha is mahaprana. Suvratah sumukha. Again visarga followed by sakara. Suvratah sumukha sukshmah. Note all those things. Again sughoshah. Gha is mahaprana. Sughoshah. Visarga followed by sakara. Sughoshah. Sughosha sukhadah. Kha is mahaprana. Sughosha sukhadah. Again visarga followed by sakara. Sughosha sukhada suhrit. We should be pronouncing that very clearly, all the letters. Sughosha sukhada suhrit. That note all those things. In the second line, manoharo jitakrodha. Dha is mahaprana. Please note these in this shloka.
सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत् सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत् सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत्. There, Urmi, I'm not hearing सुघोषः सुखदः सुहृत्. सुघोषः सुखदः सुहृत्. Once again. सुघोषः सुखदः सुहृत्. मनोहरोजितक्रोधः वीरबाहुर्विदारणः. मनोहरोजितक्रोधः वीरबाहुर्विदारणः. मनोहरोजितक्रोधः वीरबाहुर्विदारणः. सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत्. मनोहरोजितक्रोधः वीरबाहुर्विदारणः. सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत्. मनोहरोजितक्रोधः वीरबाहुर्विदारणः. सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत्. मनोहरोजितक्रोधः वीरबाहुर्विदारणः. Uttamam. We will stop there in terms of the new shlokas. We'll chant all the new shlokas that we learned today till 49. Amogha. Ra Tamah महोदय इदानीं श्रूयते वा? Shruyate. श्रूयते वा महोदय? Really सम्यक् न श्रूयते महोदय, मध्ये मध्ये स्थगनं वर्तते। Amogha. Ah, I'm extremely sorry. This is network issue. I guess we lost the audio, video, everything. You can see the screen now, Mogha.
Yes. Okay, you can see is the video is also on. I'm not able to see Yeah, anything. yes. Now it's off. It's on. Okay, I can't see anything. रामो विरामो विरतः मार्गो नेयो नयो नयः वीरः शक्तिमतां श्रेष्ठः धर्मो धर्मविदुत्तमः रामो विरामो विरतः मार्गो नेयो नयो नयः वीरः शक्तिमतां श्रेष्ठः धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः हिरण्यगर्भः शत्रुघ्नः व्याप्तो वायुरधोक्षजः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः हिरण्यगर्भः शत्रुघ्नः व्याप्तो वायुरधोक्षजः ऋतुः सुदर्शनः कालः परमेष्ठी परिग्रहः उग्रः संवत्सरो दक्षः विश्रामो विश्वदक्षिणः ऋतुः सुदर्शनः कालः परमेष्ठी परिग्रहः उग्रः संवत्सरो दक्षः विश्रामो विश्वदक्षिणः विस्तारस्थावरस्थाणुः प्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशः महाभोगो महाधनः विस्तारस्थावरस्थाणुः प्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशः महाभोगो महाधनः अनिर्विण्णस्थविष्ठो भूः धर्मयूपो महामखः नक्षत्रनेमिर्नक्षत्री क्षमः क्षामः समीहनः अनिर्विण्णस्थविष्ठो भूः धर्मयूपो महामखः नक्षत्रनेमिर्नक्षत्री क्षमः क्षामः समीहनः यज्ञयुज्यो महेज्यश्च क्रतुः सत्रं सताङ्गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् यज्ञयुज्यो महेज्यश्च क्रतुः सत्रं सताङ्गतिः सर्पदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत् मनोहरो जितक्रोधः वीरबाहुर्विदारणः सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत् मनोहरो जितक्रोधः वीरबाहुर्विदारणः धन्यवादः. Now I know last class also we couldn't do the practice session. So whoever wants to chant the shloka of last week and this week, you can start raising your hands. We will do we'll practice um, of last class and this class. 16 is here from here. Okay. Let's see who wants to do. Rushil Srinivas, I have unmuted you. I guess you are on self mute. Rushil Srinivas. राम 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 Ram Ram Ram. Yugadikrit Digavartah. युगाधिकृत्युगावर्तः नैकमायो महाशनः
अदृश्यो व्यक्तरूपश्च सहस्रतितनन्दजित् सहस्रजिदनन्तजित् सहस्रजिननन्दजित् सहस्रजिदनन्तजित् सहस्रजितनन्दजित् उत्तमम् उत्तमम्. You can mute yourself. Surabhi Sumant. इष्टो विशिष्टः. इष्टो विशिष्टः शिष्टेष्टः शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्विमर्दनः बाहुर्महीधरः. विश्वबाहुर्महीधरः. उत्तमम् उत्तमम्. धन्यवादः. सुधा के. You can mute yourself. Surabhi Sumant. सुधा के. राम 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 राम. अच्युतः. अच्युतः प्रथितः प्राणः प्राणदो वासवानुजः अपानिधिरधिष्ठानमप्रमत्तः प्रतिष्ठितः उत्तमम् उत्तमम्. The only thing is apanidhadishtanam is what we have said, but joined and said, which is very good. Uttamam. You can mute yourself. P Venkataraman. स्कन्दस्कन्दधरो धुर्यः वरदो वायुवाहनः वासुदेवो बृहद्भानुः आदिदेवः पुरन्दरः. Uttamam. Uttamam. Very good. There is nothing to no observation. No, it is very good. No corrections. Dhanyavadaha. RKK1 ban. Not sure. Maybe I forgotten the name. I'm Rekha here. Hello. Rekha. Ashokastarana अशोकस्तारणस्तारः शूरः शौरज्जनेश्वरः अनुकूलः शतावर्तः पद्मी पद्मनिवेक्षणः. Just very good. Just two observation. I didn't hear re here. Shura Shauri Janeshwarah. That is one. Padmani Bhekshanaha. Bha is Mahaprana. Shura Shauri Janeshwara. Can you say only the this one now? Shura Shauri Janeshwarah. शूरः शौरिर्जनेश्वरः. Uttamam. Similarly, Padmi Padmani Bhekshanaha. पद्मी पद्मनिवेक्षणः. Uttamam. Very good. Dhanyavadaha. Shailaja PS. Padmanabho. पद्मनाभोरविन्दाक्षः पद्मकर्पः शरीरभृत् महार्तिर्वृद्धो वृद्धात्मा महाक्षो गरुडध्वजः. उत्तमम् उत्तमम्. धन्यवादः. सुब्रमण्यन यस. नमस्कारं सर. नमस्कारम्. अतुलः. अतुलः शरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यः लक्ष्मीवान् समितिञ्जयः. उत्तमम्. Very good. Everyone have practiced very well. धन्यवादः. फणिश्री. अतुलः शरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यः लक्ष्मीवान् समितिञ्जयः. राम राम राम. उत्तमम्. राम राम राम. उत्तमम्. महालक्ष्मी बालाजी. विक्षरो रोहितो. भगिनी न श्रूयते. नमस्ते. नमस्ते. You can chat. विक्षरो रोहितो. I'm not able to see the screen. You're not able to see the screen. You can see the script with the book you have and take it. You're not able to see the sloka. You're not able to see. Yeah.
विक्षरोरोहितो मार्गः हे विक्षरोरोहितो मार्गः हेतुर्दामोदरः सः महीधरो महाभागः वेगवानमिताशनः। उत्तमं, वेरी गुड, थैंक यू। विजय शंकर। धन्यवादः। उद्भवः। Just one minute, sir. उद्भवः उद्भव क्षोभनो देवः। उद्भव शोभनो देवः श्रीगर्भ परमेश्वरः कारणं कर्ता विकर्ता गहनो ग्रहः। Thank you, धन्यवादः. There are small corrections. Udbhavah, Udbhavah. And since it is followed by ksha, you have to split there. Udbhavah, kshobano, devah. That is one. Then here, since we are joining and saying karanang karanang karta, then again vikarta gahano guhaha. It is not griha, gu guhaha. Can you chant the shloka once again? उद्भव शोभनो देवः श्रीगर्भ परमेश्वरः कारणं कर्ता विकर्ता गहनो ग्रह गुह। Guhaha. Yes, you can practice that, you will get it. Dhanyavadah. Thank you. Mohana Valambe. Vyavasayo Vyavasthanah. नमस्कार महोदय। Namaskara. व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः पररद्धि परमस्पष्टः तुष्टः पुष्टः शुभेक्षणः। उत्तमं उत्तमं, धन्यवादः। कृष्णा नारायण। नमस्कारं। नमस्कार। रामो विरामो। रामो विरामो विरतः मार्गो नेयो नयोनयः वीरः शक्तिमतां श्रेष्ठः धर्मो धर्मविदुत्तमः। I guess somebody else is also unmuted. Can you please mute yourself? Okay, good. I could hear Krishna Narayan. It was right perfectly. Thank you. Dhanyavadah. You can mute yourself. Thank you. Vaikunta Purusha Prana Pranada Pranava Prutuhu Hiranyagarbha Shatrugno Vyapto Vayuradokshajaha. Uttamam, it was good. Just a small observation. Vaikuntaha Purushaha Pranaha. Visarga I didn't hear. Pranaha. Vaikuntah Purushah Pranaha. And also Shatrugno is correct. While when we are chanting continuously, we say it as Shatrugno. Since we are splitting Hiranyagarbha Shatrugnaha. Otherwise it was perfectly good. Thank you. Dhanyavadaha. Chandrika Parasuraman. ऋतु सुदर्शनः कालः। नमस्ते महोदय। नमस्ते। ऋतुः सुदर्शनकालः। Just 1 minute. Somebody is also unmuted. Can all of you mute yourself apart from the one person who is chanting now? I'm trying to see who else is unmuted. I can't find out anybody. Chandrika, please start. Ritu Sudarshanah. ऋतुः सुदर्शनकालः परमेष्टि परिग्रहः उग्गः संवत्सरो दक्षः विश्रामो विश्वदक्षिणः। Uttamam, very good. Try. The small one is Sudarshanah Kalaha. Sudarshanah Kalaha, we don't say Sudarshanah Kalaha. And Samvatsaro, Ugra Samvatsaro Dakshaha. Those were the two things. You can just make a note of those. Otherwise, it was perfectly okay. Good. Thank you. You can mute yourself. Bhuvana Spiritual. Namaskaram, Bhavna. Namaskaram.
ओ क्षम्यतां भावना, क्षम्यतां, रियलि सॉरी, आई डिडंट. No, विस्तारस्थावरः. विस्तारस्थावरस्थाणुः प्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशः महाभोगो महाधनः. उत्तमं, वेरी गुड, थैंक यू. चित्रा त्यागराजन. नमस्ते महोदय. नमस्ते. अनिर्विण्णः. दिस् वन् अनिर्विण्णस्तविष्टो भूः धर्मयूपो महामकः नक्षत्रनेमिर्नक्षत्री क्षमः क्षामसमीहनः. उत्तमम् उत्तमं, धन्यवादः. राधा राममोहन. ओके, नमस्ते. नमस्ते. यज्ञयुज्यो महेज्यश्च क्रतुः सत्रं सताङ्गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञोऽज्ञानमुत्तमम्. उत्तमम् उत्तमं, धन्यवादः. उमा के. अस्तु जी. सुव्रतः सुमुखः. सुहृतः सुमुखः सूक्ष्मः सुघोषः सुहदः सुहृत् मनोहरो जिदः क्रोधः वीरबाहुर्विदारणः. Uttamam. The only small input is when the visarga is followed by sakara, additional sakara comes there. So you have to stress little bit. Otherwise, it was perfectly okay. You have to add a little stress. Surata sumukha sukshma. Otherwise, it was perfectly okay. Dhanyavadah. Bamini Rajagopalan. Ram Ram Ram. Ram Ram Ram. Same shloka. Suvrata sumukha sukshma. सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत् मनोहरो जिदः क्रोधः वीरबाहुर्विदारणः. उत्तमं, धन्यवादः. गोपिका. धन्यवादः. नमस्कारः. नमस्कारः. स्वापनः स्ववशो व्यापी. Oh, I didn't teach this. Sorry. Okay. My mistake. Kshamyatam. We will go back to. Sorry, I'm extremely sorry. I was going forward. We started from. Yugadikrit Digavarto. युगादिकृत् युगावर्तः नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजितनन्दजित्. उत्तमं, धन्यवादः. सुभा कृष्णन्. धन्यवादः. इष्टो विशिष्टः. इष्टो विशिष्टशिष्टेष्टः शिखण्डी चवृतो शिखण्डी नहुसो विषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः. उत्तमं, धन्यवादः. अंजना देवी. सेल्फ म्यूटेड. अच्युतः प्रतितः प्राणः. अच्युतः प्रतितः प्राणः प्राणदो वासवानुजः अपान्निधिरधिष्ठान अप्रमत्तः प्रतिष्ठितः. उत्तमं, धन्यवादः. लक्ष्मी नरसिंहन राघवन. स्कंदधरो. अडियन. स्कंदधरो धुर्यः वरधो वायुवाहनः वासुदेवो बृहद्भानुः आदिदेवः पुरन्दरः. उत्तमं, धन्यवादः. सांबवी शिवकुमार.
नमस्ते महोदय। नमस्ते। अशोकस्तारणस्तारः। अशोकस्तारणस्तारः शूरः शौरिर्जनेश्वरः अनुकूलः शतावर्तः पद्मी पद्मनिभेक्षणः। धन्यवादः। उत्तमं। VN मीना। Namaste. Can you hear me? नमस्ते। Yes, I can hear you. पद्मनाभो रविन्दाक्षः। पद्मनाभो अरविन्दः पद्मगर्भः शरीरभृत् महर्दिरुद्धो वृद्धात्मा महाक्षो गरुडध्वजः। उत्तमम् उत्तमं। धन्यवादः। धन्यवादः। नरसिंहापि अतुलः शरभो नरसिंह अतुलः शरभो भीमः। नमस्ते सर। अतुलः शरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यः लक्ष्मीवान् समितिञ्जयः। उत्तमम् उत्तमं। धन्यवादः। महालक्ष्मी B5 विक्षरोरोहितो। विक्षरोरोहितो मार्गः। विक्षरोरोहितो मार्गः हेतुर्दामोदरः सहाः महीधरो महाभागः वेगवान्मिताक्षणः। वेगवानमिताशनः। वेगवानमिताशनः। धन्यवादः। सोबिनी सैनी। हेलो। हाँ, नमस्ते। उद्भवः। ओम तत्सत्। उद्भवः क्षोभणो देवः। उद्भव शोभनो देव श्रीगर्भं परमेश्वर कर्णं कारणं कर्ता विक्रता गहनो गृहो। Once I will teach, you can repeat along with once I teach. उद्भवः क्षोभणो देवः। उद्भवः शोभनो देवः श्रीगर्भः परमेश्वरः। श्रीगर्भ परमेश्वरः परमेश्वरः विसर्ग is there. श्रीगर्भः परमेश्वरः। श्रीगर्भ परमेश्वरः करणं कारणं कर्ता। करणं कारणं कर्ता विकर्ता गहनो गुहः। विकर्ता गहनो विकर्ता गहनो ग्रहणो गुह। गुहः again visarga is there. You can practice that. That will be okay. Okay, with that we will stop the practice session today. I know I took 10 more additional time, 10 more minutes. Kshamyata, I'm extremely sorry. There were there are many still more people to practice. We'll try to do the practice session even in the next class. Please practice. All of you are definitely telling without any, most of you are telling without any mistakes. I'm very happy to be in this journey with all of you. A lot more blessed. Please continue this journey, and as always in the request, please chant Vishnu Sahasranama every day. If you're not able to chant, please listen to Vishnu Sahasranama every day. Chant as much as you've learned, and then listen from there. Please listen to the Vishnu Sahasranama. Just by listening itself, it will remove the kantaka that has come to the world today. Please continue your prayers for the welfare of the whole world. Lokaha samastaha sukhino bhavantu. Namaste. Ram Ram Ram. श्रीमते रामानुजाय नमः। राम राम राम।